येनाक्षरस महेश्वरात कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं कम्बलाच्च संज्ञायाम् इति सूत्रं समाप्तम्। तदनन्तरम् अग्रिमं सूत्रमस्ति, एकनिमेषः। अग्रिमं सूत्रमस्ति विभाषा हविरपूपादिभ्यः इति अग्रिमं सूत्रम्। विभाषा हविरपूपादिभ्यः इति अपूपादिगणः अस्ति। हविः इति शब्दः, तदनन्तरम् अपूपादिगणपठितशब्देभ्यः विकल्पेन किं भवति? यत् प्रत्ययः भवति, वैकल्पिकमस्ति। तत्र तेन यत् प्रत्ययः अपि भवति, छ प्रत्ययः अपि भवति इति उभयमपि भवति तत्र, कारणं तत्र छ यत् इति अस्ति। के शब्दः तत्र हितमित्यर्थे भवति, हितमित्यर्थे भवति। प्राकृतीय अर्थेषु इत्यर्थः। तत्र हविर्विशेषवाचिभ्यः अपूपादिभ्यश्च प्राकृतीयेषु अर्थेषु यत् वा स्यात् इत्यर्थः। पक्षे छः अर्थात् पाक्षिकरूपेण च प्रत्ययः अपि भवति। तत्र मनोरमायां तत्र विवरणमस्ति, मनोरमायां तत्र विवरणमस्ति, पश्यतु एकवारम्। अत्र पश्यतु, हविर्विशेषवाचिभ्यः तत्र किं किं भवति? हविर्विशेषवाचिभ्यः अपूपादिभ्यः प्राकृतीयेषु अर्थेषु यद्वा स्यात् इति सूत्रार्थः तत्र एवम् अस्ति। हविर्विशेषवाचिभ्यः इत्यस्य उदाहरणमस्ति हविर्निमित्तं यद् हविविशेष अर्थात् हविरूपेण यज्ञेषु हविरूपेण यत् स्थापयति तादृशविशेषवाचि शब्दाः भवन्ति, तस्य विषये उक्तम्। अपूपादिगणः अस्ति, तत्र गणे पठित ये शब्दाः भवन्ति ते तत्र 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 अपूप तण्डुल अभ्युष अनन्तरम् अभ्योष अवोष अभ्येष प्रथुक ओदन सूप पूप किण्व प्रदीप मुसल कटक कर्णवेष्टक ईर्गल अर्गल इति एते इत्यादि शब्दाः तत्र कस्मिन् अस्ति? अपूपादिगणे एते शब्दाः भवन्ति। तर्हि हविर्विशेषवाचिभ्यः इति एकविषयः, तदनन्तरं हविशेषवाचि तथा अपूपादिगणपठित प्रातिपदिकेभ्यः प्राकृतीयेषु अर्थेषु किं भवति? विकल्पेन यत् प्रत्ययः भवति इत्यर्थः। पक्षे छः इत्यपि अस्ति तत्र, पक्षे छः इत्यपि अस्ति। तर्हि एवं तस्य विवरणमस्ति। तर्हि तदनन्तरं वयम् अग्रे गच्छामः, तस्य कथं भवति रूपमिति पश्यामः। तत्र प्रथममस्ति किं किम् उदाहरणमस्ति तत्र दत्तम्? आमिक्ष्य इति एकनिमेषः।
तर्हि प्रथमम् उदाहरणमस्ति तत्र किमस्ति आमिक्ष्यं दधि आमिक्षीयम् इति अस्ति तत्र आमिक्षायै हितम् इत्यर्थे आमिक्ष्यम् आमिक्षीयम् इति शब्दद्वयम् तत्र आमिक्ष इति शब्दः अस्ति आमिक्ष आमिक्षं दधि आमिक्षं दधि इत्युक्ते तत्र एवमस्ति यदा यज्ञस्य तथा यज्ञे एवम् एक पदार्थविशेषः हविर्विशेषः अस्ति आमिक्ष आमिक्ष इत्युक्ते भवन्तः यद् हिन्दीभाषायां छेन इति यद् वदति तदस्ति अर्थात् यदा दुग्धम् उष्णं कृत्वा तत्र दधि स्थापयति चेत् वो दूत् फट् जाता है तर्हि तत्र तत्र यः द्रवरूप यः यः घररूपेण यः पदार्थः भवति स पदार्थः आमिक्ष इत्युच्यते तद् वस्तुतः यज्ञे हविर्रूपेण तस्य उपयोगः भवति तथा तस्य प्रयोगः भवति आमिक्ष इत्यस्य तर्हि तदेव तत्र उक्तम् आमिक्ष इति आमिक्षायै दधि आमिक्षायै हितम् इत्यर्थे आमिक्ष्यम् इति शब्दः तत्र दधि इत्यर्थः कीदृशदधि आमिक्षनिमित्तम् आमिक्षनिर्माणाय हितं यदस्ति तत् आमिक्ष्यम् इति तर्हि मूलशब्दः अस्ति तत्र कथं भवति आमिक्षा इति शब्दः आमिक्षाशब्दात् यत् प्रत्ययः आमिक्षाशब्दात् यत् प्रत्ययः आमिक्षायै हितम् इत्यर्थः आमिक्षायै हितम् इत्यर्थः तत्र तदेव वदति तप्ते पयसि तत्र पश्यतु तप्ते पयसि दधि निक्षिप्ते सति यद् घनीभूतं निष्पद्यते सा आमिक्षा इत्युच्यते सा आमिक्षा इत्युच्यते तर्हि तस्मै तत्र एवमस्ति तर्हि आमिक्षं दधि इति यत् प्रत्यये आमिक्षम् आमिक्षाशब्दः या भवति चेत् तत्र या भवति आमिक्षया आकारलोपः आमिक्षम् इति रूपं भवति तदनन्तरं पुनः यदि यदि छ प्रत्ययः भवति चेत् आमिक्षीयम् इति रूपं भवति आमिक्ष छ प्रत्ययस्य इ आदेशः तर्हि आमिक्षीयम् इति रूपं भवति एवं रूपद्वयम् पुरोडाश्यास्तण्डुलाः पुरोडाशीयाः पुरोडाश्याः तण्डुलाः पुरोडाशीयाः तदपि हविर्विशेषशब्दः पुरोडाशः हविस् हवि अस्ति हविर्वाचकः हविर्वाचकः अस्ति हविर्विशेषवाची अस्ति पुरोडाशः पुरोडाश्याः तण्डुलाः पुरोडाशाय पुरोडाशाय हितम् पुरोडाशाय हिताः तण्डुलाः बहुवचनमस्ति पुरोडाशाय पुरोडाशनिर्माणाय हिताः तण्डुलाः योग्याः तण्डुलाः इत्यर्थः तर्हि तत्र पुरोडाशब्दादि यत् प्रत्ययः भवति तर्हि पुरोडाश्याः इति बहुवचने रूपं भवति च प्रत्ययः भवति चेत् पुरोडाशीयाः इति बहुवचने रूपं भवति इ आदेशः भवति इति द्वयं हविर्विशेषवाचि तस्य उदाहरणं दत्त्वा तदनन्तरं पुनः अपूपादिगणपठितशब्दानाम् एकम् उदाहरणं ददाति अपूपाय योग्यम् अपूपाय हितम् अपूपाय हितम् इत्यर्थे अपूपेभ्यः बहुवचनं करोति एकः अपूपः न अपूपेभ्यः हितम् एकापूपेन किमपि न भवति गृहे तेन कारणेन बहुवचनं कृतवान् अपूपेभ्यः हितम् इत्यर्थे तत्र किं भवति अपूपेभ्यः हितम् इत्यर्थे अपूपीयम् इति शब्दः अथवा अपूप्यम् इति शब्दः यत् प्रत्ययः भवति चेत् अपूप्यम् च प्रत्ययः भवति चेत् अपूपीयम् इति भवति तत्र एवं शब्दः तर्हि अग्रिमं सूत्रम् अस्ति तस्मै हितम् तस्मै हितम् इति अस्ति तस्मै हितम् इति अग्रिमं सूत्रम् तस्मै हितम् इति स्पष्टं तस्मै हितम् इति तद्धिताः अनन्तरं कस्य
माइक कौन अस्ति हाँ प्रसाद राइट तस्मै हितं तद्धिताः न्यायप्रातिपदिकात् प्रत्ययः परश्च इति सर्वविधिषु तत्र सर्वं भवति तस्मै हितम् इति विधिसूत्रं तस्मै हितम् अस्मिन् अर्थे चतुर्थ्यन्तात् यथा विहितं प्रत्ययः स्युः इति तत्र दत्तमस्ति भवन्तः द्रष्टुं शक्नुवन्ति मनोरमायां मूलसूत्रे तु किमपि नास्ति मूलसूत्रे तु उदाहरणमेव दत्तम् अर्थः स्पष्टः तथापि तत्र दत्तं मनोरमायाम् अस्मिन् अर्थे हितम् इत्यर्थे चतुर्थ्यन्तात् यथा विहितं प्रत्ययः स्युः यथा विहितं प्रत्ययः स्युः इत्यर्थः चतुर्थ्यन्तात् यथा विहितं प्रत्ययः स्युः तस्मै हितम् इति अस्ति एतत् सर्वं बहु बहु अत्यन्तम् अनिवार्यं तदा वयं सर्वदा प्रयोगमपि कुर्मः एतादृशशब्दाः सन्ति अत्र सर्वे शब्दाः यदा उदाहरणं पश्यतु तत्र पश्यतु वत्सीयः इति उदाहरणं दत्तं वत्सीयः वत्सीयः वत्सेभ्यः हितः वत्सीयः वत्सीयः गोधुक् इति अस्ति वत्सीयः गोधुक् वत्सेभ्यः हितम् सः यः गोधुक् वत्सेभ्यः पयः शिष्ट्वा दोग्धि स एव उच्यते वत्सीयः इति यः गोदोहनं करोति गोधुक् सः यदा वत्सानां कृते किञ्चित् दुग्धं तत्र स्थापयित्वा अवशिष्टं सः स्वीकरोति सः वत्सीयः गोधुक् किमर्थं सः वत्सेभ्यः हितं करोति सः वत्सेभ्यः हितं करोति इति वत्सीयः भवति सः यदि यदि पूर्णं दुग्धं स्वीकरोति वत्साय किमपि न स्थापयति तर्हि सः दुष्टः तर्हि एषः तथा नास्ति वत्सीयः एवम् एवं वत्सीयः छ प्रत्ययः भवति अत्र छ प्रत्ययः भवति वत्सीयः वत्सेभ्यः हितं वत्सेभ्यः हितः इदानीं गोधुक् अस्ति इति कृत्वा वत्सेभ्यः हितः गोधुक् इत्युक्ते यः दोहनकार्यं करोति सः गोदोहनकार्यं यः करोति सः गोधुक् इति अस्तु तर्हि पश्यतु तत्र एवमस्ति शङ्कवेहितं शङ्कव्यं शङ्कवेहितं दारु शङ्कव्यं शङ्कु इत्युच्यते शङ्कु इत्युक्ते शङ्कु इत्युक्ते किं भवति उकर्णान्तशब्दः यत् यत् भवति शङ्कव्यम् इति भवति शङ्कु शङ्कुशब्दः शङ्कुशब्दात् किं भवति तत्र उगवादिभ्यो यत् इति सूत्रं तत्र उक्तमस्ति उकर्णान्तशब्दः अस्ति खलु उगवादिभ्यो यत् इति सूत्रेण तत्र किं भवति तत्र यत् प्रत्ययः भवति शङ्कु इति शङ्कु इत्युक्ते यदा वयम् एकं सरलम् उदाहरणं वदामि चेत् अत्यन्तं प्रसिद्धं शङ्कु अस्ति भवन्तः यदा वृषभशकटम् इत्यादिकं पश्यति तस्य तत्र चक्रं भवति तच्चक्रं चक्रानन्तरं तत्र एक दण्डः स्थापयति तत् चक्रं न निर्गच्छेत् इति कृत्वा एकः दण्डः भवति तद् वस्तुतः शङ्कु इत्युच्यते शङ्कु जानाति खलु यदा एवं शङ्कु चक्रं चक्रानन्तरं चक्रं न गच्छति इति एकः शङ्कु स्थापयति तद् शङ्कु इति वदति तदनन्तरं यदा यदा ग्रामेषु वयं पश्यामः यदा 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 दारु काष्ठम् इत्यादिकं यदा यदा भिन्नं करोति विकीर्णयति तद् तत्र तत्रापि स्थापयति एकः शङ्कु स्थापयति पुरातनकाले तद् यद् यत् इदानीं भवन्तः न जानन्ति कदाचित् तत्र शङ्कु इति वदति शङ्कु इति तद् तथा शब्दः तर्हि शङ्कवेहितं शङ्कवेहितम् इत्यर्थे एवमस्ति खलु रामायणे अस्ति खलु रामायणे कैकेयी एवं कृतवती इति वदति खलु दशरथः यदा युद्धं कुर्वन्नासीत् तदा तस्य रथस्य शङ्कु गतः तर्हि तसा कैकेयी तस्याः अङ्गुलिं तत्र स्थापयित्वा तस्य रक्षणं कृतवान् इति अनन्तरकाले पत्न्यै वरं न देयम् इति तथा वदति तर्हि पत्न्यै वरं ददाति चेत् कष्टं भवति अन्तिमम् अन्ततो गत्वा तथि दशरथः तदनुभूतवान्
तरी सहादस्य दशरथस्य कथा अस्ति खलु तत्र शंकु इति शब्दः अस्ति तत्र शंकु इति तरी एवं शंकवेहितम् इत्यर्थे शंकव्यम् इति शब्दः शंकवे इति शंकु इति उकारान्त शब्दः तेन कारणेन उगवादिभ्यः यत् इति यत् प्रत्ययः भवति यत् प्रत्ययः भवति चेत् शंकुया तत्र पुनः तत्र शंकुया इति स्थिते तत्र ओर्गुणः इति गुणः भवति शंकुया तदनन्तरं पुनः किं भवति वान्तोयि प्रत्यये इति सूत्रेण तत्र अया अवादेशे शंकव या शंकव्य इति रूपं भवति शंकव्यम् इति रूपं भवति शंकव्यम् तदनन्तरं पुनः किमस्ति अग्रिमं सूत्रमस्ति शङ्कवेहितं शङ्कव्यं दारु दारु इति काष्ठम् इत्यर्थः गवेहितं गव्यं गवेहितं गव्यम् अथवा गोभ्योहितम् अत्र गोभ्योहितम् इत्यत्र तत्र दत्तमस्ति गोभ्योहितं तृणादिकम् इत्यर्थः गोभ्योहितं गोभ्यः हितं तृणादिकं तृणादिकं तत्र भवति खलु यदा यदा तृणादिकमस्ति यदा गवां कृते बहुहितं भवति तद् गोभ्योहितम् इत्यर्थे तत्र गो गव्यमिति गोशब्दः एवं प्रक्रिया समानम् अस्ति गोशब्दः गोशब्दात् तत्र यत् प्रत्ययः गो य अवादेशे गव्य इति गवादिलक्षणं यत् हविष्यम् इति शब्दः अस्ति हविषययोग्यं तत्र हविषयहितं हविषयहितम् इत्यर्थे हविष्यशब्दात् यत् प्रत्ययः भवति हविष्यम् इति रूपं भवति हविशब्दः हविशब्दः गवादिगणे भवति हविशब्दः गवादिगणे पठितः शब्दः तेन कारणेन तत्र हविशब्दात् यप्रत्ययः यत् प्रत्ययः भवति तर्हि विभाषा हवि इत्यत्रापि विभाषा हविशब्दः उक्तमस्ति तर्हि किमर्थं छप्रत्ययः न भवति इति प्रश्नः तर्हि तस्य उत्तरं विभाषा हविः इत्यत्र तु हविर्विशेषवाचिनामेव ग्रहणं व्याख्यानात् तत्र हवि इदानीं पूर्वसूत्रे विषये विभाषा हविरपूपादिभ्यः इति उक्तं तत्र किं भवति तत्र यत्प्रत्ययः हवि भवति तदनन्तरं पुनः छप्रत्ययः विहितः परन्तु तस्य विशेषः हविर्शब्दः नास्ति हविर्विशेषवाचिनामेव ग्रहणम् आमिक्षा पुरुडाश इत्यादि हविर्विशेषवाचिनामेव तत्र ग्रहणं भवति हविः स्वरूपं न स्वरूपपरं नास्ति तत् हविशब्दस्य नास्ति तेन कारणेन तत्र अयं विषयः नास्ति तर्हि हविशब्दः गवादिगणे पठितः शब्दः तेन कारणेन तत्र हविषेहितम् इत्यर्थे हविषेकृतम् इत्यर्थे हविष् के लिए उपयुक्त इत्यर्थमे तत्र हविशब्दात् यत् प्रत्यये हविष्यम् इति रूपं भवति हविष्यम् इति रूपं भवति पुनः शरीराद्यवयवाद् यत् एतादृशसूत्रं पूर्वमपि आगतमस्ति वयं दृष्टवन्तः तत्र तत्र कण्ठे भवम् इत्याद्यर्थे कण्ठ्यम् इत्यादि रूपाणि वयं पठितवन्तः अत्र शरीरावयवयात् हितार्थे अस्ति अत्र चतुर्थी समर्थ तत्र किमस्ति शरीरावयवविशेषवाचकात् शरीरावयवविशेषवाचकात् चतुर्थ्यन्तात् हितम् इत्यर्थे यत् प्रत्ययः स्यात् छस्य अपवादः किं किं भवति शरीरावयवविशेषवाचकः यदा कण्ठः नासिका इत्यादि विशेषवाचः तेभ्यः चतुर्थ्यन्तेभ्यः किं भवति हितम् इत्यर्थे हितम् इत्यर्थे यत् स्यात् यत् प्रत्ययः भवति
स्पष्टमस्ति अन्यत् किमपि नास्ति तत्र वक्तव्यं विशेषतया सूत्रं पूर्णं तस्मै हितम् इति विषयः अत्र स्वीकर्तव्यः तस्मै हितम् इति अनुवृत्तिरूपेण स्वीकर्तव्यं तद् अग्रेपि भवति तस्मै हितम् इति इदानीं चलति अग्रे तस्मै हितं तद्धिताः इत्यादि अन्ये सर्वे विषयाः यथा पूर्वं भवति तर्हि शरी पश्यतु कण्ठ कण्ठाय हितम् इति किम् उदाहरणमस्ति कण्ठ्यं दन्त्यं दन्त्यम् इति उदाहरणमस्ति दन्तेभ्यः हितं दन्तेभ्यः हितं यदा कोल्गेट् टूत्पेस्ट् दन्तेभ्यः हितमिति तादृशं यत्किमपि अस्ति तत् दन्तेभ्यः हितं दन्त्यं पुनः दन्तेभ्यः तत्र किं वदति दन्तशब्दात् यप्रत्ययः भवति यप्रत्ययः भूत्वा यस्येति च इति अकारलोपः भवति दन्त्यमिति शब्दः कण्ठ्यं कण्ठ्यमिति कण्ठेभ्यः योग्यमिति वक्तव्यं नास्ति कण्ठाय योग्यमिति वक्तव्यम् तर्हि दन्तेभ्यः योग्यमिव कण्ठेभ्यः योग्यं न भवति कण्ठाय योग्यं भवति कण्ठाय हितम् इति कण्ठाय हितम् इत्यर्थे कण्ठ्यं यदा कण्ठसुतारकवटी तद् कण्ठ्यमस्ति किमर्थं कण्ठाय हितमस्ति नास्ति खलु किञ्चित् एवम् आगच्छति आयुर्वेद कण्ठसुतारकवटी इति वदति तर्हि कण्ठ्यमस्ति किमर्थं कण्ठस्य कृते हितमस्ति अस्तु नासिकायाः कृते योग्यं नासिकायै योग्यम् इत्यर्थे किं भवति नासिकायै योग्यं यदा किमपि सूघ्णि किमपि भवति यदा नासिकायै योग्यं भवति तद्हितं भवति तद् नस्यम् इति भवति तत्र एकविशिष्टमस्ति वार्तिकमपि अस्ति नस् नासिकायाः इति नासिकायाः स्थाने तत्र नस् आदेशः भवति नासिकायाः स्थाने नस् आदेशः भवति इति नस् नासिकायाः इति सूत्रं वार्तिकं नस् नासिकायाः इति वार्तिकम् नस् नासिकायाः इति तत्र वार्तिकं भवति तर्हि नासिका यत् नासिकायाः नासिका इति शब्दस्य स्थाने नस् इति आदेशः तर्हि नस् या नस्य इति एवं भवति नाभये हितम् इत्यर्थे नाभ्यं रथचक्रविषयः नाभि शरीरावयवः अस्ति खलु शरीरस्य अवयवः नाभि अस्माकं शरीरावयवः नाभि नाभये योग्यम् नाभये योग्यम् इत्यर्थे नाभये योग्यं नास्ति हितं नाभये हितम् इत्यर्थे नाभि इति शब्दात् यत् प्रत्ययः यस्येति चेति कारलोपः नाभय नाभ्यं रूपं भवति सन्दर्भवशात् प्रसङ्गवशात् षष्ठाध्यायस्य एकं सूत्रम् अत्र उच्यते शरीरावयवविषये एव तत्र चर्चा चलति परन्तु कुत्रचिदेवं किञ्चित् आदेशविषयकं प्रतिपादनीयं तेन कारणेन आचार्यः प्रसङ्गवशात् षष्ठाध्यायस्य प्रथमपादस्य एकं सूत्रम् आनीतवान् मध्ये ये च तद्धिते इति यादौ तद्धिते परे ये च तद्धिते इत्युक्ते यकारादि तद्धितप्रत्यये परे किं भवति शिरशब्दस्य शीर्षन् इति आदेशः स्यात् यादौ तद्धिते परे तत्र शीर्षन् इति अनुवर्तते शीर्षन् इति शब्दः तत्र अनुवर्तते तस्य अनुवृत्ति करणीयं शीर्षन् छन्दसि इति सूत्रमस्ति शीर्षन् छन्दसि इति सूत्रमस्ति तस्मात् सूत्रात् शीर्षन् इति शब्दस्य अनुवृत्तिरिति भावः शीर्षन् इति तत्र
एवं अभवत्। तर्हि कथं भवति? शीर्षशब्दः शीर्षशब्दात् शिरसे हितम् इत्यर्थे शिरशब्दः मूलशब्दः शिरस् शिरसे हितम् इति लौकिकविग्रहः शिरसे हितम् इत्यर्थे शिरस् इति शब्दात् यत् प्रत्ययः भवति शिरस् प्रत्ययात् यत् प्रत्ययः भवति शिरस् शब्दात् प्रातिपदिक सो तत्र शिरस् इति शब्दस्य स्थाने शीर्षन् इति आदेशः भवति शीर्षन् या शीर्षन् या अस्तु तर्हि तत्र शीर्षण इति शब्दात् या भवति चेत् शीर्षण्य इति भवति शीर्षण्य इति तत्र तत्र एतस्मिन् अर्थे शीर्षण्य इति भवति अन्य तद्धिते इति किमर्थम् इति प्रश्नः अस्ति अर्थात् तद्धितप्रत्यये परे इति किमर्थम् उक्तं यत्र तद्धितप्रत्ययः नास्ति तत्र अयम् आदेशः न भवति यदा पश्यतु अत्र शिरः शिरः इच्छति इति शिर इच्छति इति शिरस्यति इति रूपमस्ति प्रत्युदाहरणं शिरस् शिरस्यति इति तद्धित तत्र तद्धितप्रत्ययः नास्ति शिरः इच्छति इति शिरस्यति इति अत्र एकं प्रत्युदाहरणमपि दत्तं तत्र शीर्षन्नादेशः न भवति तत्र तथा न भवति शीर्षण्यः इति अन्य सर्वं भवन्तः जानन्ति तत्र शीर्षन् इति वस्तुतः अन्नन्तशब्दः अस्ति अन्नन्तशब्दः अस्ति चेत् टिलोपः भवितुम् अर्हति परन्तु ये च भावकर्मणोः इति सूत्रेण तत्र प्रकृतिभावः भवति तेन कारणेन तत्र टिलोपः न भवति एतद् विशेषतया इदानीं वक्तव्यं नास्ति बहुवारम् अभवत् इति कृत्वा अहं न अहं न उक्तवान् न अहम् उक्तवान् अस्तु वाक्येशेषु इति अग्रिमं सूत्रं वाक्येशेषु इति वार्तिकं वाक्येशेषु यदि केशः शरीरावयवः यदि केशशब्दाः तत्र केशे विवक्षिते तत्र तत्र किं भवति विकल्पेन भवति तत्र किं शीर्षन्नादेशः तत्र विकल्पेन तत्र शीर्षन्नादेशः भवति इति वाक्येशेषु इति केश अर्थे विवक्षिते तत्र शिरःशब्दस्य शीर्षनादेशः विकल्पेन भवति इत्यर्थः एतेषु वाच्येषु य यकारादिस्तद्धितः तस्मिन् परे शिरसः शीर्षनादेशो वा स्यात् इति तत्र पश्यतु तत्र दत्तमस्ति केशेषु वाच्येषु यो यकारादिः तस्मिन् परे शिरसः शीर्षन्नादेशः वा स्यादित्यर्थः विकल्पेन भवति तेन किं भवति तत्र शिर तत्र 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 वसुधः विवक्षा अस्ति केशः केशः इति विवक्षा शिरस्याः शिरस्याः इति केशः इति भवन्ति तत्र केशः इति शिरः इति वयम् उभयदापि वयं प्रयोगं कर्तुं शक्नुमः न केशाः सन्ति इत्यर्थे अपि भवति तर्हि शीर्षण्याः इत्यपि रूपं भवति शिरःशब्दात् यत् प्रत्ययः भवति चेत् शिरस्य इत्यपि रूपं भवति एवं रूपद्वयं भवति शीर्षनादेशः भवति शीर्षण्याः केशाः यदि यत् प्रत्ययः भवति चेत् शिरस्याः केशाः इति रूपद्वयं भवति अचिशीर्ष इति वाच्यम् इदानीं यादिप्रत्यये परे एवम् उक्तं यादौ तद्धिते अजादौ तद्धिते परे शीर्ष इति वाच्यम् इति उक्तम् अजादितद्धितप्रत्यये परे किं भवति शिरसः शीर्षन् इति आदेशः न भवति शीर्ष इति आदेशः भवति नकारः नास्ति शीर्ष आदेशः भवति अजादिप्रत्यये परे यदा यदा स्थूलशिरस इदम् स्थूलशिरसः इदम्
इत्यर्थे तत्र अजाति तद्धित प्रत्यये परे एवं भवति स्थूल शिरसः इदम् इत्यर्थे तस्येदम् इति सूत्रेण अण् प्रत्ययः भवति स्थूल शिरसः इदम् इत्यर्थे स्थूल शिरसः इदम् स्थूल शिर संबंधी स्थूल शिरसः इदम् इत्यर्थे तस्येदम् इति सूत्रेण अण् प्रत्ययः भवति तर्हि स्थूल शिरस् अण् आदिवृद्धि स्थूल शिरस् आ तदा तत्र शिरस् इत्यस्य स्थाने शीर्ष इति आदेश प्रसंगवशात् उक्तं तद् वस्तुतः अत्र एतेन प्रकरणेन संबंधी विषयः नास्ति परन्तु अत्र शिरसः शीर्षनादेशः इत्यादिकम् अभवत् इति प्रसंगवशात् अयं विषयः अत्र प्रतिपादितः अयं विषयः अत्र प्रतिपादितः प्रसंगवशात् आगतं वार्तिकं तत्र एवम् एतेन एतेन प्रकरणेन सह हित संबंधी विषयः नास्ति अत्र तथा नास्ति प्रसंगवशात् आगतम् तदेव स्वीकरणीयं तर्हि स्थूलशिरस् स्थूलशिरसः इदम् इत्यर्थे स्थूल शीर्षम् इति रूपं भवति शिरसः स्थाने कः आदेशः भवति शीर्ष आदेशः भवति तर्हि स्थूल स्थूलशीर्षम् इति स्थूलशीर्षम् खल यव माष तिल वृष ब्रह्मणः च खल यव माष तिल वृष ब्रह्मणश्च इति अग्रिमं सूत्रं खल यव माष तिल वृष ब्रह्मणः च एतेभ्यः शब्देभ्यः हितमित्यर्थे यत् प्रत्ययः भवति अनुवर्तते यत् प्रत्ययः तस्मै हितम् इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च घलादिभ्यः चतुर्भ्यः चतुर्थ्यन्तेभ्यः हितम् इत्यर्थे यत् स्यात् इत्यर्थः अत्र वृषशब्दः अस्ति वृषशब्दः अकारान्तः एव गृह्यते न तु नकारान्तः इति पश्यतु एतदपि एकवारं द्रष्टव्यं वृषन् इति न भवति अकारान्तः भवति वृषशब्दः अत्र अकारान्त एव गृह्यते न तु नकारान्तः तत्र पश्यामः एकैकम् उदाहरणं प्रथममस्ति खलाय हितं खल्यम् खलाय हितं खल्यम् इति खलः खलः नाम यदा कृषिक्षेत्रे यद् उपयुज्यते तदेव खलः इति स दुष्टः इत्यर्थः नास्ति खलः करोति दुर्वृत्तं नूनं फलति साधुषु सः खलः नास्ति खलः इत्युक्ते खलनायकः इति वयं वदामः खलु खलनायकः इति स संस्कृते अस्ति खलनायकः संस्कृतशब्दः खलनायक् औ सत्यं भवतः किं वसन्ति अरे अत्यमस्ति रे निरञ्जनस्य बहुवासः तर्हि पश्यतु खलः इति न सुभाषितमस्ति खलु खलः करोति दुर्वृत्तं नूनं फलति साधुषु दशाननो अहरत् सीतां बन्धनं तु महोदधेः इति सुभाषितमस्ति खलः दुर्वृत्तं करोति परन्तु तस्य फलं तु सज्जनैः अनुभोक्तव्यं भवति उदाहरणाय दशाननः रावणः सीतायाः हननं कृतवान् हरणं कृतवान् दशाननो अहरत् सीतां बन्धनं तु कस्य अभवत् समुद्रस्य अभवत् बन्धनं तु महोदधेः समुद्रबन्धनं कृतं खलु रावणेन रामेण तर्हि बन्धनं तु कस्य अभवत् समुद्रस्य अभवत् समुद्रेण किं दुष्टता कृता समुद्रेण किमपि न कृतं कृतवान् रावणः परन्तु कष्टं कस्मै समुद्राय एवं दशाननो अहरत् सीतां बन्धनं तु महोदधेः इति तर्हि खलः करोति दुर्वृत्तं खलः इत्युक्ते दुष्टः तर्हि खलनायकः इति संस्कृते तद् हिन्दीभाषायां खलनायक् इति वदति तर्हि खलाय सः खलः नास्ति अत्र अत्र खलः इति अत्र खलः इति किं वदति भवन्तः खलिहान् इति वदति खलु खलाय इदम् अस्तु
पुनः यवायहितं यव्यम्, यवायहितं यव्यम्। इदानीम् अहं पश्यामि मम एम्ए छात्राणां कृते मया एव प्रातःकाले पञ्चवादने दूरवाणीं कृत्वा उत्थातव्यं भवेत् इति मन्ये। मृणालिं त्यक्त्वा अत्र कोऽपि न दृश्यते। श्वः आरभ्य पञ्चवादने अहं दूरवाणीं करिष्यामि सर्वाभ्यः। किं मृणाली सम्यक् ओवर् कृत्वा निद्रां करोति वा न जानामि। कठिनमस्ति। खलायहितं खल्यं, यवायहितं यव्यं, माषायहितं माष्यं, तिलायहितं तिल्यं, वृषायहितं वृष्यम् इति भवति। तर्हि एवमेवम् उदाहरणानि भवन्ति तत्र। ब्रह्मणा ब्रह्मणेहितं, ब्रह्मणेहितं किं भवति? ब्रह्मणेहितं ब्राह्मण्यम् इति भवति। ब्रह्मणेहितं ब्राह्मणकेलीय योग्य हितं ब्राह्मण्यम् इति। तत्र तत्रापि प्रकृतिभावेन ब्रह्मन् इति शब्दः प्रकृतिभावेन तत्र किं न भवति? तिलोपः न भवति। तत्र चकारात् तत्र च इति तत्र उक्तमस्ति। खल, यव, माष, तिल, वृष, ब्रह्मणः च इति तत्र दत्तमस्ति। तत्र चाग्रहणेन तत्र किं भवति? चाग्रहणेन एकः शब्दः इतोपि योजनीयः, रथ्या इति शब्दः। रथाय हिता इति रथ्या। चकारस्य अनुक्तसमुच्चयार्थत्वादिति भावः। तत्र किमस्ति? चकारग्रहणं कृतं, परन्तु तस्य कृते समुच्चयाय अन्यत् किमपि न दत्तमस्ति। चकारग्रहणं करोति चेत् तत्र अन्यः कश्चन शब्दः अपेक्षितः न? चकारग्रहणाय किमपि समुच्चयार्थं किमपि आवश्यकं खलु? तथा नास्ति। तेन कारणेन आचार्यः एकं सामान्यम् एकम् उदाहरणं चकारग्रहणेन दत्तं, रथ्या इति। तस्य एवमेव समुच्चयार्थकचकारस्य समावेशेन तत्र रथशब्दस्य प्रयोगः कृतः, चात् रथ्या इति तत्र। तस्य परन्तु रथशब्दस्य किमर्थं ग्रहणं कृतम् इति विषये कुत्रापि विवरणं तथा किमपि न दृश्यते। अस्तु, तथा किमपि न दृश्यते। चकारस्य अनुक्तसमुच्चयार्थत्वादिति भावः इति। चकारस्य मनोरमायाम् एतावदुक्त्वा अग्रे गतम्। चकारस्य किमस्ति? चकारस्य अनुक्तसमुच्चयार्थत्वादिति भावः। तत्र किमपि तथा उक्तं नास्ति। एवं तावदुक्त्वा अग्रे गच्छामः। तर्हि खलयवमाश